विना वेंकटेशं ननाथो ननाथः सदा वेंकटेशं स्मरामि स्मरामि। हरे वेंकटेश प्रसीद प्रसीद प्रियं वेंकटेश प्रयच्छ प्रयच्छ। श्री गुरुभ्यो नमः। Analysis of yogic diet and modern diet इति विषयम् आश्रित्य स्वकीयं शोधपत्रमहं प्रस्तुतुम् उपस्थितोऽस्मि। प्रथमतः अत्यन्तं व्युत्पन्नाः विविधविषयेषु निष्णाताः विद्वांसः अत्र उपस्थिताः सन्ति। तेभ्यः सर्वेभ्यः अपि वन्दनानि विधाय विशेषतः ईदृशं पत्रप्रस्तावं कर्तुम् अवकाशं प्रदत्तवद्भ्यः अस्य विश्वविद्यालयस्य कुलपतिवर्येभ्यः माननीयेभ्यः आचार्येभ्यः प्रोफेसर राणी सदाशिवमुनि महाभागेभ्यः धन्यवादाः प्रयच्छ अहं स्वकीयविषयं यथाशक्ति यथामति उपस्थापयिष्यामि। वस्तुतः आधुनिक आहार पद्धति मॉडर्न डाइट प्रकारः कश्चित् इदानीं प्रसिद्धः अस्ति। यौगिक आहार पद्धतिः इति च काचित् प्रसिद्धा प्राचीना पद्धतिः वर्तते। अनयोः मध्ये कतरत् गरीयः पक्षः इति चिन्तनम् अस्माभिः विधातव्यं। येन च आधुनिककाले कथं तस्य उपयोगः इति चिन्तयितुं शक्यते। एकमस्ति यः कश्चित् शोधः भवतु, शोधस्य दार्शनिकी काचित् भूमिः भवति, तस्य चिन्तनं किञ्चित् भवत्येव। यदि तत् न भवति चेत् सः शोधः एव न भवति इति वक्तव्यम् आपतति। अस्य मन्तव्यस्य आधारः कः इति चेत् भारतीय समाजव्यवस्थां पश्यामः अथवा या काचित् व्यवस्था भवतु तत्र धर्मः अर्थः कामः मोक्षः एतत् पुरुषार्थचतुष्टयं केनचित् आकारेण भवत्येव। तत्र पुरुषार्थेषु मोक्षप्राप्तिः इति पुरुषार्थः क्वचित् स्यात् क्वचित् नापि स्यात्, किन्तु धर्मः अर्थः कामः एतत् त्रयं तु सम्पाद्यमस्ति। सुखप्राप्तिः इति सामान्यतः सर्वेषां लक्ष्यमस्ति। तत्र किमुच्यते, सुखं प्राप्तुं किम् आवश्यकम् इति चेत् मुख्यं साधनमस्ति बुद्धिः। शुद्धा बुद्धिः आवश्यकी अस्ति। शुद्धा बुद्धिः एव कामधेनुः इति कथ्यते। शुद्धा हि बुद्धिः किल कामधेनुः इति अर्थः। अस्याः शुद्धायाः मते बुद्धेः लाभः कथं भवति इति चेत् आहारशुद्ध्या भवति। तर्हि भारतीय चिन्तनस्य वैदिकचिन्तनस्य मूलमस्ति आहारशुद्धिः। तर्हि आहारः इति शब्देन केवलं भोजनमस्माभिः न चिन्त्यते, आधीयन्ते इति आहारः। यः विषयः येन इन्द्रियेण गृह्यमाणः अस्ति सः सर्वोऽपि आहारः इति शब्देन अभिधीयते। तत्र ईदृशः आहारः अपि विभक्तः अस्माकं गीताशास्त्रेण सात्विकः राजसः तामसः। तद् आहार स्वीकारेण तादृशी बुद्धिः भवति। बुद्धेरपि त्रैविध्यमुक्तं सात्विकी राजसी तामसी। ईदृशं विवेचनम् अस्माकं शास्त्रेषु उपलभ्यते। किन्तु मॉडर्न साइंस दृष्ट्या यदि आलोचयामः तर्हि तत्र तु एव अस्ति विवरणं यत्किञ्चित् अस्माभिः वक्तुं शक्यते। केवलं रोगः भवति चेत् तद् रोगस्य यत् उपध्यमिति उच्यते तद् न भोक्तव्यम्। विशेषनियमः कोऽपि अत्र मॉडर्न साइंस मध्ये न दृश्यते। अनेन किं भवति, सामाजिकस्तरे बुद्धिवृद्धिः न भवति। बुद्धिमन्तः उत्पद्यन्ते चेत् समाजः रक्षितो न भवति। समाजः समजः इति शब्दद्वयम् अमरकोशे प्रयुक्तमस्ति। समाजः मनुष्याणां, समजः जन्तूनां, प्राणिनां इति तत्र उच्यते। समाजस्य निर्माणार्थं प्रथमम् आहारशुद्धिः अपेक्षिता अस्ति। इदानीं योगसाधकस्य आहारः प्राचीनकाले कीदृशः आसीत् इति इदानीं पश्यामः।
suitable diet for yoga sadhakas इति तत्र अन्नम् अत्यन्तं महत्वपूर्णम् अंगमस्ति आहार is very essential to maintain body as well as mind आहारेण अनेकानि कार्याणि अस्माभिः सम्पाद्यन्ते विविधानि कार्याणि तत्र पुनः अत्यन्तं रिच न्यूट्रिशन्स अत्र अस्माकं आहारे भवन्ति तेषां कारणात् बॉडी बिल्डिंग शरीरस्य निर्माणं शरीरस्य वृद्धिः इति अत्यन्तं सुलभतया अन्नभोजनेन जायते अन्नात् एव कलविमानि भूतानि जायन्ते इत्यादि शास्त्रमस्ति पुनः फूड एव तत्र एनर्जी सोर्स ऊर्जायाः अत्यन्तं महत्वपूर्णः आहारः भवति अन्नम् अत्र हृदयस्य यत् कार्यमस्ति रक्तसञ्चारादिकं तत् अन्नेनैव भवति बॉडी टेम्परेचर अपि अन्नेनैव रक्षितं भवति यादृशम् अतः उष्णकाले शीतं जलं न पेयम् अधिकं शीतं जलं न पेयम् घर्मकालः अस्ति चेत् कटलादिकं पातव्यम् एवं प्राचीनैः नियमाः कृत्वैव स्थापिताः सन्ति तत्र दृष्टिः कीदृशी आवश्यकी न प्राचीनकाले विज्ञानं नासीत् इति भावयन्ति बहवः ईदृशाः नियमाः विज्ञानम् अविज्ञाय कर्तुमेव न शक्यते अतः प्राचीनैः योगिकाहारनिमित्तकाः ये नियमाः विहिताः ते सर्वे ज्ञात्वा एव विज्ञानपूर्वकमेव कृताः सन्ति इति विवक्षा पुनः नेक्स्ट मध्ये अत्र ब्रह्मचारी मिताहारी त्यागी योगपरायणः अब्दादूर्ध्वं भवेत् सिद्धो नाट्यकार्या विचारणा इत्येवं हठयोगप्रदीपिकायाम् उक्तमस्ति नाम ब्रह्मचारी ब्रह्मणि चरति इति ब्रह्मचारी विद्याध्ययनशीलः ज्ञानमार्गे रतः इत्यादयः मिताहारी आहारस्य मितिः परिमाणं योग्यं भवेत् परिमाणम् एकैकस्य शरीरस्य अपेक्षया भिद्यते तद् तेन पुरुषेण अवगम्य निश्चेतव्यम् इत्येव शास्त्रस्य नियमः सर्वस्यापि कामन् जनरल एकम् उच्यते किन्तु निश्चयेन भिन्नं भिन्नमिति अन्यत् भवति पुनः त्यागी भवेत् योगपरायणः डेली प्रैक्टिशनर योग प्रतिदिनं योगं वदति सः योगी न योगम् आचरति तर्हि योगस्य लक्षणं समत्वबुद्धियुक्तः सन्नेव आसन प्राणायामादि अभ्यासं यः करोति यमनियमाद्यभ्यासं करोति सः योगपरायणः इति कथ्यते एवं भूतः मुख्यतः तस्य मिताहारः इति सूचना प्रदत्ता अस्ति पुनः सुस्निग्धमधुराहारः चतुर्थांश विवर्जितः भुज्यते शिवसंप्रीत्यै मिताहारस्य उच्यते इति क्वालिटी ऑफ फूड कथं भवेत् अन्नं सुस्निग्धमधुराहारः वयं सर्वे प्रायः वेदशास्त्र तज्ञाः प्रायः तथा स्मः अतः अस्मत्कृते केनापि वक्तव्यं नास्ति सुस्निग्धः आहारः भवेत् इति मन्ये किन्तु बहिः गच्छामश्चेत् प्रायः आहारविषये अत्यन्तं घोरं विचित्रं दर्शनं दृश्यते अतः तत्र वक्तुमिदम् अस्माभिः आलोचनीयमस्ति चतुर्थांशविवर्जितः आकण्ठं भुक्त्वा तत्र कष्टमेव अनुभवति अतः योगी भवितुमिच्छति कश्चित् तर्हि सः योगसाधकः चतुर्थांश 1 क्वार्टर वाटर भवेत् पुनः 1 क्वार्टर एयर फ्री वायु यथा गच्छति तथा स्थानं स्यात् भुज्यते शिवसंप्रीत्यै मूड ऑफ at the time of eating भोजनकाले चित्तं दहनं भवेत् अत्यन्तं प्रसन्नं चित्तं भवेत् कोपः अथवा गृहेपि भाषणम् अकृत्वा भोजनं नाम तदर्थमेव उक्तं तत्र वस्तूनां ध्वनिः न स्यात् कोपः भवति चेत् ठक् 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 इति ध्वनिं कुर्वन्ति तादृशः ध्वनिः मास्तु अतः तूष्णीं भोजनमेव उक्तमस्ति शिवसंप्रीत्यै एवं क्वाण्टिटि मिताहारः अत्र उक्तः पुनः कट्वं लवण तीक्ष्ण
लवणोष्ण हरित शाक सौवीर तैल दिल सरक्षप मध्य मत्स्याम अजानि मांस दधितक्र कुलत्थ कोलपि कोलपिण्याक हिंगूल लशुन लशुनाद्यमवत्समाहु पश्यन्तु अत्र अपथ्यमपि उच्यते पथ्यकरमपि उच्यते अत्यन्तं कटु अत्यन्तं आम्लं अत्यन्तं तीक्ष्णं लवणयुक्तम् उष्णं हरित शाक हरी सब्जी की लोकभाषायां वदामः ग्रीन सब्जी शाकाहारिकं तत्सर्वमपि बहु अधिकं भवति चेत् अपथ्यमेव भवति अतः योगिना तत्सर्वं न भोक्तव्यम् इति भोजनविषये अपथ्यकारणात् न भोक्तव्यम् इति प्रतिषेधः पुनः पथ्यकारणात् भोक्तव्यम् इत्यादि गोधूमशाली यवशाटिक शोभनानन्दं क्षीराज्य खण्ड रवनीत सितामधूनि शुण्ठी पटोल कपल आदि कपंच शाकं मुद्गादि दिव्य मुदकंच यमीन्द्रवत्सम् एवं रूपेण अत्र wheat rice barley milk ghee honey brown sugar dry ginger pure water moong इत्यादि सर्वं भोक्तव्यमिति निर्देशः कृतः अस्ति एतदस्ति पथ्यम् यदनन्तरं भवति हठयोगानुसारेणेव भोजनमहितं विद्यात् पुनरस्योष्णीकृतं वृक्षम् अतिलवणमलयुक्तं कदशन शाकोत्कटं वर्ज्य पश्यन्तु भोजनमहितं विद्यात् पुनरस्योष्णीकृतं यत् पुनः उष्णीकृतमस्ति भोजनं तद् अहितमिति योगिना न भोक्तव्यम् अधुना वयं फ्रीज़् उपयोगं कुर्मः फ्रीज़् मध्ये अन्नं संस्थाप्य दिनद्वयानन्तरमपि तदेव भक्ष्यामः यदि योगसाधकः बुभुक्षुः कश्चित् अस्ति तर्हि तेन पूर्णरूपेण फ्रीज़् परित्यागः एव कर्तव्यः इति आपतति मया इदं नोच्यते हठयोग प्रतिपिकाकारेण महाभारते इदम् उच्यते excess salty and acidic food imbalance the system. In fact, salt directly affects the heart rate and makes heart beats faster and heats the body. अत्यन्तं लवणयुक्तं युज्यते चेत् ईदृशः विपरिणामः देहे भवति देहस्य औष्ण्यं वर्धते पुनः हीट वृद्धिकारणात् हार्ट रेट अपि वर्धते इत्यादिकं वर्धते. Many different kinds of vegetables should not be cooked together because chemical reaction can disturb the digestive system and disturb the body functions. पूर्वकाले अनेक शाकयुक्तं भोजनं वत्सरे एकस्मिन् दिने निर्दिष्टम् आसीत्. यथा केषुचित् प्रान्तेषु लक्ष्मीपूजनं भवति भाद्रपदमासे भवति तदा 16 शाकनिर्मितं भोजनं भवति किन्तु सर्वदा तद् न कर्तव्यमिति निषेधः आसीत्. कस्यचित् इच्छा भवेत् तदर्थं तत्काल निर्धारणं कृत्वा स्थापितमासीत्. इदानीं तु प्रायः सर्वत्र मिक्स् वेज् इति प्रचारः जातः अस्ति. लोके सर्वदा एव इदं प्रसिद्धं जायमानमस्ति तद् निषिद्धमस्ति इति वदति. ईदृशं न भोक्तव्यम् इति. यदि स्वास्थ्यं रक्षितुम् इष्यते चेत् न भोक्तव्यम्. पुनः पुष्टं सुमधुरं स्निग्धं गव्यं धातुप्रपोषणं मनोभिलषितं योग्यं योगी भोजनमाचरेत्. स्वीट फूड घी मिल्क इत्यादिकं सर्वमपि साधकः भक्षयेत्. तादृशं भक्षयति चेदेव स्वास्थ्यवृद्धिः भवति इत्यादि. पुनः धातूनामपि समानता तिष्ठति. एतत् सर्वं प्राचीनानां विषये अस्ति. अत्रैव तैत्तिरीयोपनिषत् मन्त्राः केचन सन्ति. अन्नं ब्रह्मेति विजानाः अन्नाद्यैव कल्पिमानि भूतानि जायन्ते अन्नेन जातानि जीवन्ति अन्नं न विद्यात् तद्व्रतम् अन्नम् अशितं त्रेधा विधीयते तस्य स्थविष्ठो भागस्तत्पुरीशं भवति यन्मध्यमस्तन्मांसं योनिमात् तन्मनः. अतः मनसः उत्पत्तिप्रक्रिया अत्र वर्णिता अस्ति. अस्माकं आहार शुद्धौ सत्त्वशुद्धिः इति यत् कन्सेप्ट् अस्ति या सिद्धान्तः अस्ति तस्य सर्वापि प्रक्रिया विज्ञानरूपेण वर्णिता अस्ति. किं भुज्यते चेत् किं भवति तस्य अन्तिमः सूक्ष्मः यः भागः भुक्तस्य अन्नस्य तत् मनः भवति इति पार्थिवत्वं मनसः भुक्तमस्ति. ईदृशं मनः भवति चेदेव शुद्धं मनः भवति तर्हि एव तत् स्वात्मप्रतिबिम्बग्रहणे समर्थः भवति.
स्वस्य आत्मनः यः चैतन्यस्य प्रतिबिम्बः तस्य यथावत् ग्रहणम् आवश्यकम् आत्मसाक्षात्कारार्थम्। अतः पुनः गीताशास्त्रेष्वपि अनेकविधानि पद्यानि वयम् उपलभामहे। अन्नात् भवन्ति भूतानि परजन्यात् अन्नसम्भवः, यज्ञात् भवति परजन्यो यज्ञः कर्मसमुद्भवः, युक्ताहारविहारस्य युक्तचेष्टस्य कर्मसु युक्तस्वप्नावबोधस्य योगो भवति दुःखः। The body is nourished and sustained by the food only. So the food has the major healing capacity. Food, ahara, behavior, vihara and thought process, cheshta must be reasonably good and accepted by all. Yukta ahara, yogya ahara, yuktatvam ahare bhavati सर्वेषाम् अविरुद्धतया यत् तत् सिद्धान्तः इति कथ्यते। तर्हि सर्वेषाम् अविरुद्धता यत् भवति स एव योगः, सर्वेषामपि अनुकूल्यं स्यात्। अत्र इदं वक्तुमिच्छामि यत् मुख्यतः किं जायमानमस्ति, अस्मिन् काले आहारविषये अवधानं कोऽपि न ददाति, स्वास्थ्यमिच्छति, किन्तु आयुर्वेदे स्वास्थ्यस्य लक्षणम् उच्यते समदोषो समाग्निश्च समधातुमलक्रियः प्रसन्नात्मेन्द्रियमनो स्वस्थेत्यभिधीयते। एवं वयं सर्वे जानीमः ईदृशं लक्षणमस्ति, किन्तु तादृशं लक्षणलक्षितम् यद् वस्तु स्वास्थ्यं तत् प्राप्तुम् अस्माकं श्रमः, अस्माकं कष्टम्, अस्माकं मनः तादृशं कष्टम् अनुभवितुं नेच्छति। तत्र त्रैविध्यं पुनः आहारस्य उक्तं सात्विकः राजसः तामसः इति। Lord Krishna explained rajasika food and tamasika food which are not useful to sadhaka, and only satvika food is better to sadhaka. Satvikam eva annam bhoktavayam ayush sattva balarogyam sukha priti vivardhanaah rasya snigdha sthira hridyaah ahara satvika priyaah. According to Bhagavad Gita, food which increases lifespan, purity, strength, health, joy and cheerfulness. Such food is juicy, fatty, wholesome and pleasing to the heart. Through overeating, one becomes rogi, and through sattvic food, one becomes yogi. Atyantam भोजन प्रभावादेव कश्चित् योगी भवति, कश्चित् रोगी भवति। यः रोगी भवति सः अन्येषामपि रोगम् उत्पादयति। स्वयं रुग्णः कश्चित् यदि वदेत् अहं रोगी भवामि, किमस्ति अहं रोगी भवामि, भवतु अहं खादिष्यामि इति। अरे भवान् रोगी भवति चेत् अन्यस्यापि रोगोत्पादकः भवान् भवति। अतः भवान् जागरूकः भवतु इति बुद्धिः देया। एवमेव भवति। अतः योगित्व संपादनाय साधनेन ईदृशः आहारः स्वीकर्तव्यः। तत्र राजसिकः आहारः यः त्याज्यः युक्तः कट्वं लवणात्युष्ण तीक्ष्णरोक्षविदाहिनः आहारः राजसस्येष्टाः दुःखशोकामयप्रदाः। The foods that are bitter, sour, saline, excessively hot and dry, pungent and burning are liked by the rajasic and are productive pain, grief and disease. तादृशं रोगोत्पादकः आहारः राजसिकैः इष्यते। पुनः तामसिकः आहारः यातयामं गतरसं भूतिपर्युषितं चेत् उच्छिष्टमपि च मेध्यं भोजनं तामसप्रियम्। अत्र उच्छिष्टमपि च मेध्यम् इति उपनिषदं पश्यामश्चेत् अनेकाः कथाः सन्ति। तन्मध्ये दाल्भ्यस्य काचित् कथा। दाल्भ्यः उच्छिष्टं भक्षयित्वा स्थापितवान् आसीत्, तदेव पुनः श्वेतकेतोः पितामहः उच्छिष्टमेव स्वीकृत्य गतवान्। दाल्भ्येन पृष्टं जलमपि स्वीकरोतु इति। तदा तेन उक्तं मरणकालः आगच्छति इदानीं यदि इदं न भक्ष्यामि, अतः त्वदुच्छिष्टान् माशान् अहं भक्षयिष्यामि, किन्तु त्वदीयं जलमपि मास्तु। उच्छिष्टं जलं किमर्थम्? उदपानं कुत्रचित् लभ्यते, जलं पास्यामि। एवं रूपेण प्राचीनकाले साधकाः नियमानां पालनं कृत्वा उच्छिष्टभक्षणादि परित्यागं कुर्वन्ति स्म।
तादृशं यथाशक्ति वारयन्ति स्म। ईदृशं सर्वं किमर्थं नाम सत्त्वशुद्धे एतत् सर्वम् अस्ति चेदेव सत्त्वशुद्ध्यादिकं भवति, तदस्ति चेदेव सामर्थ्यं भवति। कश्चित् यदि पृच्छेत् ईदृशनियमपालकः अत्यन्तं शक्तिमान् भवति वा, व्यायामादिकं कृत्वा शरीरसामर्थ्यं जिम् इत्यादि गत्वा शक्तिमान् भवति वा? अरे जिम् इत्यादिकं गत्वा शक्तिः न भवति। जिम् इत्यादि द्वारा अर्जितं यद् बलं तद् वस्तुतः बलं नास्ति। यत् मानसिकं बलं, यच्च आहारादि द्वारा सिद्धं यद् बलं, शास्त्रज्ञानोक्तं यद् बलं, तत् बलमेव वस्तुतः बलं भवति। एतद् अस्माभिः अवगन्तव्यं। योगासनादिद्वारेण प्राप्तं बलमेव भवति। एवमत्र वैलक्षण्यं दृश्यते। आधुनिककाले तु मया तु नेट् मध्ये अन्विष्टं, तत् योजयितुमत्र कष्टमनुभूतवान्। अतः स्लैड् मध्ये न दर्शयामि, किन्तु अन्वेष्टुं शक्यते। आधुनिकाहारपद्धतौ अत्यन्तं सुरापानादिकमपि तत्र आहारयोग्यमिति निर्णीतमस्ति। तत् योग्यं स्यादपि, देशभेदेन स्यादपि। क्वचित् अत्यन्तं शीतप्रदेशः, तद्देशे तु तत् औषधवत् स्वीकुर्युः जनाः, किन्तु सर्वथा तत् युक्तम् इति तैरपि नोच्यते। अत्यन्तमेव युक्तमिति आधुनिकैरपि नोच्यते। अतः तादृशस्य आहारस्य त्यागः एव शास्त्रेण यथा बोधितः तथैव आधुनिकैरपि उच्यते। तर्हि आधुनिकानां निरूपणं यदस्ति तदल्पं यदल्पं तन्मर्त्यः। यो वै भूमा पदमृतम्। अतः भूम्नः स्वरूपेण भूमाकारेण यद्वर्णनम् उपलभामहे शास्त्रेषु, तदेव वर्णनम् आश्रित्य अस्माकं निर्णयः कर्तव्यः। स्वबुद्ध्या निर्णयः, स्वशास्त्राध्ययनेन निर्णयः कर्तव्यः। अतः वैदिकं विज्ञानम् आहारविषयकं ईदृशं सर्वेषामपि उपकारकमस्ति। एतदर्थम् अयं दानः विषयस्य प्रस्तावः। इदानीं लघु कश्चित् शोधप्रस्तावः उच्यते। अल्पकालेन निमेषद्वयेन निरूपयामि। ईदृशं यत् निरूपणं कृतम् अस्य प्रायोगिकं स्वरूपं दीयताम् इति यदि कश्चित् वदति, तर्हि सर्वकारपक्षतः कश्चित् धनलाभः भवेत्। तदर्थं द्वौ पुरुषौ नियोक्तव्यौ। यः नियोक्तव्यो नाम केवलं निरीक्षणीयो स्तः। यः सामान्यं जीवनं जीवति सः तथैव मॉडर्न स्टाइल मध्ये जीवनं जीवतात्। यः वैदिकपद्धत्या जीवति तस्य आहारादिकं च वयं परिशीलयामः। 5 वर्षाणि यावत् तस्य स्टेट्मेंट् दीयते उभयोः, तयोः आचार्ययोः अपि दातव्यं। पुनः 5 वर्षानन्तरं काचित् परीक्षा कर्तव्या। तस्यां परीक्षायां प्रश्नानां समाधानानि दृष्ट्वा निर्णयः कर्तव्यः। तर्हि समाधानानि दृष्ट्वा निर्णयः कथं कर्तुं शक्यः इति शङ्का भवेत्। तर्हि उत्तरमस्ति मनोमयी वाक् इति शास्त्रेण उक्तमस्ति। अतः यावत् 5 वर्षाणि यावत् ते यादृशम् आहारं स्वीकृत्य जीविष्यन्ति, तादृशानेव प्रश्नानाम् उत्तराणि तादृशान्येव दास्यन्ति। तद्वारेण निर्णयः कर्तुं शक्यः। देशस्य देवस्य धर्मस्य रक्षणार्थमयं योग्यो वा अयोग्यो वा। ईदृशः शोधप्रस्तावोऽपि भवितुमर्हति इति मम दृष्ट्या यत्किञ्चित् यथाशक्ति यथामति उपस्थाप्य सर्वेभ्यश्च धन्यवादाः प्रणामान् च विनिमित्य विरमामि स्तः। येषामपि प्रश्नः अस्ति चेत् कृपया पृच्छन्तु, यथाशक्ति पृच्छन्तु।